नमस्कारः। न्यायसिद्धान्तमुक्तावल्याः पाठे पुनः भवतां समेषां स्वागतम्। विगतदिने यत्र ग्रन्थः परित्यक्तः आसीत् तत् आरभ्यते। स्पर्शस्तस्यास्तु विज्ञेयो ह्यनुष्णा शीतपाकजः नित्या नित्या च सा द्वेधा नित्या स्यादणुलक्षणा। तत्र पृथिव्याः निरूपणं प्रचलति स्म। तत्रैव क्रमे अत्र प्रोच्यते यत् तस्याः नाम पृथिव्याः स्पर्शः अनुष्णाशीतः पाकजश्च बोध्यः। अर्थात् अनुष्णाशीतः पाकजश्च स्पर्शः। पृथिव्याः यः स्पर्शः भवति सः अनुष्णाशीतः भवति, पाकजश्च भवति। अर्थात् पाकजस्पर्शोऽपि केवलं पृथिव्यामेव, परन्तु अनुष्णाशीतस्पर्शः केवलं पृथिव्यां न भवति, परन्तु पृथिव्यां यः स्पर्शः पाकजः सः अनुष्णाशीतोऽपि भवति इति अभिप्रायः। अर्थात् पृथिव्याः स्वाभाविकः यः स्पर्शः सः अनुष्णाशीतः पाकजश्च। सेयं पृथिवी नित्या नित्या च सा द्वेधा, नित्या भवति अनित्या च भवति तथा च द्विविधा भवति। नित्या स्यादणुलक्षणा, अणुलक्षणा पृथिवी नित्या भवति, अर्थात् परमाणुरूपा पृथिवी नित्या भवति। अनित्या च तदन्या स्यात् सैवावयवयोगिनी, सा अनित्या या पृथिवी भवति सा अवयवयोगिनी भवति। अर्थात अणुलक्षणा या पृथिवी सा नित्या, अणुलक्षणायाः पृथिव्याः भिन्ना या पृथिवी सा अनित्या, सैव अनित्या पृथिवी अवयवयोगिनी अपि प्रोच्यते। अनया रीत्या नित्या नित्या च सा द्वेधा, अनित्य नित्या स्यादणुलक्षणा, अनित्या च तदन्या स्यात् सैवावयवयोगिनी इति रीत्या पृथिव्याः विषये कारिकावल्यां प्रतिपादितम्। तस्यैव व्याख्यानमिदानीं न्यायसिद्धान्तमुक्तावल्यां प्रस्तूयते। स्पर्श इति प्रतीकं धृत्वा, स्पर्श इति तस्याः पृथिव्याः, तत्र उक्तमस्ति कारिकावल्याम् अनुष्णाशीतपाकजः इति। तस्य विषये ग्रन्थकारः व्याख्यायां स्वयमेव वदति यत् अनुष्णाशीतस्पर्शवत्वं वायावपि वर्तते इत्युक्तं पाकज इति। तथा च अनुष्णाशीतस्पर्शवत्वं द्रव्यद्वये विद्यते, पृथिव्यामपि विद्यते वायावपि विद्यते। परन्तु पृथिव्यां यः स्पर्शः अस्ति स स्पर्शः अनुष्णाशीतः सन् पाकजः भवति। वायौ यः स्पर्शः सः केवलम् अनुष्णाशीतः भवति, पाकजः न भवति। तथा च इत्थं च पृथिव्याः स्पर्शो अनुष्णाशीतीति ज्ञापनार्थं तदुक्तं। पाकजस्पर्शवत्वमात्रं तु लक्षणम् अधिकस्य वैयर्थ्यात्। तर्हि उच्यते यदि लक्षणार्थमेव वक्तव्यं तर्हि पाकजस्पर्शवत्वमेव लक्षणं पर्याप्तं भवति। यतोहि पाकजस्पर्शः केवलं पृथिव्यामेव भवति। तत्र अनुष्णाशीत इति विशेषणस्य उपादानं निरर्थकम्। यतोहि तेन विशेषणेन कस्यचिदपि व्यावृत्तिर्नैव कर्तुं शक्यते, नैव व्यावृत्तिः अपेक्षिता। यतोहि तादृशं विशेषणम् अव्याप्ति अतिव्याप्त्यादिवारकं न भवति। अतएव लक्षणे तादृशं विशेषणं नैव देयं यद् अव्याप्ति अतिव्याप्त्यादिवारकं न भवति चेत्। तर्हि अनुष्णाशीत इति विशेषणं कथञ्चिदपि अव्याप्त्यादिवारकं न भवति इति नोपादेयमेव। तर्हि किं वक्तव्यं? केवलं पाकजस्पर्शवत्वमात्रमेव वक्तव्यम्। तदेवाह पाकजस्पर्शवत्वमात्रं तु लक्षणम् अधिकस्य वैयर्थ्यात्। यतोहि अधिकं यदस्ति, अनुष्णाशीत इति पदं यदस्ति तत्तु व्यर्थमस्ति, तस्य किञ्चिदपि प्रयोजनं नास्ति, कस्यचन उपयोगस्तस्य नास्ति। अतएव स परित्यक्तव्यः। लक्षणार्थं स नोक्तः, किन्तु केवलं प्रतिपादनार्थमेव, ज्ञापनार्थमेव।
इदं बोधयितुं यत् पृथिव्यां यः पाकजस्पर्शः भवति स अनुष्णाशीतः भवति। एतदर्थमेव अनुष्णाशीतपाकजः इति प्रोक्तम्। लक्षणार्थं तु केवलं पाकजस्पर्शवत्वकथनमेव पर्याप्तं स्यात्। अतएव अधिकं लक्षणघटकं न भवति, अधिकं तु केवलं ज्ञापनार्थमेव उपयुक्तम्। तदेवाह ग्रन्थकारः। इत्थञ्च पृथिव्याः स्पर्शो अनुष्णाशीत इति ज्ञापनार्थं तदुक्तम्। पाकजस्पर्शवत्वमात्रं तु लक्षणम् अधिकस्य वैयर्थ्यात्, यतोहि अधिकं यदस्ति तद् व्यर्थमस्ति, अतः तस्य कश्चिदपि उपयोगः नास्ति, नैव दातव्यः। इदानीं तावत् यदि पाकजस्पर्शवत्वं लक्षणं क्रियते चेत् तर्हि तस्य लक्षणस्य पटादौ अव्याप्तिः भवेत् इति आशङ्कते। यतोहि पाकवशात् घटरूप विपरिणामः जायते। पाकवशात् घटे रूपम् अन्यद् उत्पन्नं भवति, परन्तु पाकवशात् पटे रूपम् अन्यद् उत्पन्नं न भवति। अयम् अभिप्रायः एवं वक्तुं शक्यते। पटस्यापि यदि कदाचित् पाकः क्रियते, पाको नाम विजातीयतेजः संयोगः, विलक्षणतेजः संयोगः, तर्हि विलक्षणतेजः संयोगः यदि पटेपि क्रियते चेत् तर्हि पटेपि पूर्वरूपपरावृत्तिर्दृश्यते। ज्वलितः पटः परिवर्तितः भवति, तत्र रूपान्तरं भवति। यदा तत्र पटादौ कदाचित् विलक्षणतेजः संयोगः क्रियते तदा पटेपि रूपान्तरं दृश्यते। तर्हि अस्य कथनस्य कः अभिप्रायः? अस्य कथनस्य अयम् अभिप्रायः भवति यत् यथा घटादौ परमाण्वादौ यादृशं रूपं स्यात् तादृशमेव रूपं घटादौ भवति इति न, अपितु पाकवशाद् रूपपरावृत्तिः दृश्यते सर्वत्रापि घटादौ, परन्तु पटादौ तथा न भवति। तन्तुषु यद्रूपं भवति तादृशमेव रूपं पटादौ जायते। तर्हि तत्र पटादौ यद्रूपम् उत्पद्यते तद्रूपं तस्मिन् स्थले तन्तुरूपाज्जायमानं यद् पटादिरूपं तद्रूपं पाकजं न भवति, किन्तु अवयवरूपजन्यं भवति, अवयवगुणजन्यं भवति। तर्हि तद्रूपं किमपि विशिष्टमस्ति। एतदेव मनसि निधाय अत्र प्रश्नः क्रियते यत् पाकजस्पर्शः पटादौ नास्ति, तस्मिन् पटादौ यत्र पाकवशाद् रूपपरावृत्तिर्नैव जाता, किन्तु तन्तुभिः जायमानमेव रूपं यत्र विद्यते तस्मिन् पटादौ पाकजस्पर्शस्तु नास्ति। सस्पर्शः यः विद्यते सस्पर्शः पाकजः नास्ति। सस्पर्शस्तु अवयवस्पर्शजन्यः, यथा अवयवरूपजन्यः जन्यं रूपं भवति पटादौ, तथैव अवयवस्पर्शजन्यः स्पर्शोऽपि भवति पटादौ। तर्हि अवयवस्पर्शजन्यः स्पर्शः पटादौ विद्यते, सस्पर्शः पाकजः नास्ति, पाकेन नैव उत्पादितः। तर्हि पाकजस्पर्शः पटादौ नास्ति, तर्हि लक्षणसमन्वयः न भवेत्, अव्याप्तिः स्यात्। इमाम् अव्याप्तिं वारयितुं ग्रन्थकारेण प्रोक्तं यत् पाकज अनुष्णाशीतपाकजः इति यत् कारिकावल्यां प्रोक्तं तस्य अभिप्रायः कः? अन्यः अभिप्रायः अस्ति। कः अभिप्रायः तद्वदति। पाकजस्पर्शवद्वृत्ति द्रव्यत्वव्याप्य जातिमत्वं। पाकजस्य अस्य अनुष्णाशीतपाकजः इति यदुक्तं कारिकावल्यां तस्य अर्थः भवति। अर्थात् पाकजस्पर्शवद् यद् विद्यते तस्मिन् विद्यमान या द्रव्यत्वव्याप्या जातिः तादृशजातिमत्वम् अत्र अपेक्षितमस्ति। तर्हि एतादृशं लक्षणं तु पटादौ अपि सम्यक्तया गच्छति विनैव दोषम्।
तथा ही पश्यतु पाकजः स्पर्शः घटे विद्यते पाकज स्पर्शवान घटः भवति घटे विद्यमाना द्रव्यत्व व्याप्य जातिः पृथिवीत्व जातिः सा पृथिवीत्व जातिः यथा घटे विद्यते तथैव पटेपि विद्यते तथैव तन्तुष्वपि विद्यते तर्हि पटादौ तन्तुषु सर्वत्रापि पाकजस्पर्शवद्वृत्ति द्रव्यत्व व्याप्य जातिमत्वं समन्वेति विनैव काञ्चिदपि समस्याम् अतएव लक्षण समन्वयः भवति तदेव उक्तमत्र स्पर्शस्तस्यास्तु विज्ञेयो हिनुष्णा शीतपाकजः इति। इदानीं द्वितीयायां पंक्तौ यत् प्रोक्तमासीत् नित्या नित्या च सा द्वेधा ततः प्रतीकमादाय व्याख्यायां सिद्धान्तमुक्तावल्यां ग्रन्थकारः वदति नित्येति सा पृथिवी द्विविधा द्वेधा नाम द्विविधा नित्या अनित्या च इत्यर्थः। तर्हि का पृथिवी नित्या भवति अणुलक्षणा अणुलक्षणा लक्षणं नाम स्वरूपं तर्हि परमाणुस्वरूपाया पृथिवी परमाणुरूपाया पृथिवी सा पृथिवी नित्या भवति इति अभिप्रायः। का अनित्या तस्य विषये प्रोच्यते अनित्या तु तदन्या स्यात् सैवावयवयोगिनी सा च त्रिधा भवेद्देहम् इन्द्रियं विषयस्तथा। अनित्या तु तदन्या स्यात् तदन्या नाम अणुलक्षणायाः पृथिव्याः अन्या या पृथिवी सा अनित्या सैव पृथिवी अवयवयोगिनी अवयववती अवयवी अवयविनी इति प्रोच्यते अवयवयोगिनी पुनश्च सैव अवयवयोगिनी पृथिवी अनित्या भवति सैव च अवयवयोगिनी पृथिवी त्रिधा विभक्ता भवति देहम् इन्द्रियं विषयस्तथा इति तस्य त्रयो भेद तस्याः पृथिव्याः त्रयो भेदाः देहम् अर्थात् पार्थिवः पार्थिवं देहं पार्थिवम् इन्द्रियं पार्थिवः विषयः सा च त्रिधा भवेद्देहम् इन्द्रियं विषयस्तथा। तदन्य तदन्या नाम परमाणु भिन्ना पृथिवी परमाणुलक्षणायाः पृथिव्याः भिन्ना द्वैणुकादि रूपा सर्वापि अनित्या इत्यर्थः। अर्थात् यतोहि परमाणुभ्यः द्वैणुकत्रसरेणादिक्रमेण अस्य जगतः उत्पत्तिर्जायते तर्हि द्वैणुकादारभ्य सर्वापि पृथिवी अनित्या भवति इति अभिप्रायः। तदेवाह परमाणुभिन्ना पृथिवी द्वैणुकादिरूपा सर्वापि अनित्या इत्यर्थः। सैव अनित्या पृथिवी अवयववती इत्यर्थः। सैव अनित्या पृथिवी सैव अनित्या पृथिवी अवयववती भवति अवयविनी भवति इति अभिप्रायः। अर्थात अनित्याया पृथिवी सा सर्वापि पृथिवी अवयववती भवति अवयविनी भवति इति अभिप्रायः। इदानीं तावत् प्रश्नः समुपस्थितो भवति यत् अवयविनः सत्तायां प्रमाणं किमस्ति अवयविनः सत्ता कथं स्वीकर्तव्या तदेव अत्र प्रश्नमुखेन समुपस्थाप्यते प्रथमम् अनन्तरं तु तस्य समाधानं दीयते। ननु अवयविनी किं मानम् अवयविनी प्रमाणं किमस्ति भवान् अवयविनः अनित्यतां वदति परन्तु अवयविनः सत्त्वे प्रमाणमेव किमस्ति कुतः एवं वक्तुं शक्यते अवयविनः सत्त्वे अस्माकम् अनुभव एव प्रमाणं यतोहि यदा तावत् लज्जा रक्षणाय धारणस्य अपेक्षा भवति तर्हि वस्त्रधारणम् अपेक्षितं भवति यदा जलानयनस्य अपेक्षा भवति तदा घटापेक्षा भवति घटेन जलमानीयते वस्त्रेण लज्जा रक्षिता भवति परन्तु न तन्तुभिः नैव च मृत्तिकाभिः जलमानीयते तर्हि कथं तावद् एवं भवदति भवान् यत् तत्र प्रमाणं नास्ति अवयविनी तर्हि प्रश्नः भवति अवयविनी किं मानं तदाह पूर्वपक्षरूपेण परमाणुपुञ्जैरेवोपपत्तेः न हि भोः यदा भवान् वदति घट इति तर्हि घटः कः
घटः कश्चन अतिरिक्तः न भवति। घटस्तु वस्तुतः परमाणुसमूह एव। तथैव अन्यत्रापि अवगन्तुं शक्यते, सर्वत्रापि, सर्वत्र स्थले तथैव अवगन्तुं शक्यं। तत्र बौद्धैः एका कथा अस्मिन् विषये प्रतिपाद्यते। तां कथां नैव श्रावयामि, परन्तु तस्याः सारः यः भवति तं वदामि। तथा च एकः रथः भवति। को नाम रथः? रथः नाम वस्तुतः कश्चन अतिरिक्तः पदार्थः न भवति, अपितु अनेकेषां वस्तूनां समवायः यः भवति, समग्रता या भवति, संघातः यः भवति, समूहः संघातः यः भवति, पुञ्जः यः भवति, सः पुञ्ज एव रथ इत्युच्यते। यदि एकैकशः सर्वे अर्थाः दूरीक्रियन्ते चेत् तर्हि कुत्रापि रथः नावशिष्टो भवति। अश्वाः दूरीकृताः, तस्य चक्रः दूरीकृतः, तर्हि अनया रीत्या चक्रादिकं यदा दूरीकृतम्, अश्वः दूरीकृतः, पुनश्च अन्यदपि अवयवान्तरं यदस्ति तत्सर्वमपि यदि दूरीकृतं तर्हि रथः कुत्र अवशिष्टो भवति? न कुत्रचिदपि। तर्हि रथो नाम वस्तुतः सामग्री मात्रं, संघातमात्रं। तर्हि बौद्धास्तावद् एवं वदन्ति यत् संघात एव तत्र विद्यते, संघातेनैव सर्वमपि कार्यं प्रचलति। तत्र किमपि कार्यं संघातं विना न प्रचलति। सर्वमपि यद् भवति तत् संघातवशादेव जायते इति ते वदन्ति। तर्हि यथा लज्जारक्षणार्थं तन्तूनामेव धारणं भवति वस्तुतः, तन्तवः एव एकस्मिन् व्यूहविशेषे अवस्थिताः पट इत्युच्यन्ते, तथैव मृत्तिकैव एकस्मिन् व्यूहविशेषे अवस्थिता घट इत्युच्यते। तर्हि परमाणुपुञ्जैरेवोपपत्तैः, परमाणुपुञ्जः यः अस्ति तेनैव पुञ्जेन, तेन समूहेन, तस्य समूहेनैव सर्वमपि कार्यं प्रचलति इति स्वीकर्तुं शक्यं। तर्हि अवयविनि किं प्रमाणमस्ति इति न वक्तुं शक्यते। तथा च एवम् अवगन्तव्यं, यथा घटः इति प्रत्यक्षतः अनुभूयते इति भवान् वदति, तर्हि घट इति व्यवहारः भवति इति तु स्वीकुर्मः, परन्तु स व्यवहारः घटम् आधारीकृत्य भवति। घटः सः कश्चन विलक्षणः पदार्थः। यतोहि नैयायिकानां कः सिद्धान्तः? नैयायिकास्तावद् वदन्ति तन्तवः भिन्नाः, पटः भिन्नः, मृत्तिका भिन्ना, घटः भिन्नः। तर्हि मृत्तिका घटयोः यदि भेदः, तन्तुपटयोर्यदि भेदः, तर्हि तन्तून् विहाय तन्तुभ्यो व्यतिरिक्तः पटः दर्शनीयः, मृत्तिकातः व्यतिरिक्तः पटः दर्शनीयः, परन्तु न कश्चिदपि मृत्तिकातः व्यतिरिक्तं घटं दर्शयितुं पारयति, न वा तन्तुभ्यो व्यतिरिक्तं पटं दर्शयितुं पारयति। तर्हि एतत्तु स्वीकर्तव्यमेव यत् यत्र तन्तवः तत्रैव पटव्यवहारः, यत्र मृत्तिका तत्रैव घटव्यवहारः। भवद्भिः नैयायिकैः एवं स्वीकर्तव्यं यत् तत्र तन्तवोऽपि सन्ति, पटोऽपि विद्यते, मृत्तिकापि विद्यते, घटोऽपि विद्यते। द्वयमपि स्वीकर्तव्यं भवता। यतोहि भवान् वदति यत् मृत्तिकया जलानयनादिकं न भवितुमर्हति, अत एव मृत्तिकातः घटः जायते। मृत्तिका कारणं, कपालद्वयं कारणं, घटस्तु कार्यम्। तर्हि कार्यकारणयोः अभेदस्तु नास्ति भवतां मते, कार्यकारणयोः भेदः। तर्हि कपालद्वयं कारणं, घटः कार्यं, कार्यकारणयोः कश्चन भेदः। तर्हि भवतां मते यत्र घटः उपलभ्यते तत्र वस्तुद्वयम्, एकः घटः, अपरः कपालद्वयम्।
तथैव पटस्थलेपि अवगन्तव्यं। पटः कश्चन भिन्नः अस्ति, तन्तवः भिन्नाः सन्ति, तर्हि एतद्द्वयमपि भवद्भिः स्वीकर्तव्यं। मया तु केवलम् एकमेव, अस्माभिस्तु घटः न स्वीक्रियते, पटः न स्वीक्रियते, तर्हि अस्माकं मते लाघवं भवति। यतोहि वयं केवलं पुञ्जैरेव कार्यनिर्वाहः भवति इति स्वीकुर्मः। तर्हि पुञ्जैरेव यदि कार्यनिर्वाहः सम्भवति चेत् तर्हि अवयविनः सत्ता नैव स्वीकर्तव्या इति प्रश्नकर्तुः अभिप्रायः। तदेव अत्र उच्यते, ननु अवयविनि किम्मानं परमाणुपुञ्जैरेवोपपत्तेः। इदानीं तावत् प्रश्नः क्रियते न्यायदृशा, यद् भवान् वदति परमाणुपुञ्जैरेव उपपत्तिः सम्भवति, तर्हि तत्तु न सम्भवति। कुतः? यतोहि एकः परमाणुः प्रत्यक्षः न भवति, तर्हि परमाणुसमूहोऽपि प्रत्यक्षः न भविष्यति। यदि तावद् एकः पिशाचः अप्रत्यक्षः, तर्हि पिशाचसमूहोऽपि अप्रत्यक्षः एव। एकः परमाणुः अप्रत्यक्षश्चेत् परमाणुसमूहोऽपि अप्रत्यक्षः एव भवेत्। तर्हि यदि परमाणवः अतीन्द्रियाः, तर्हि घटादीनामपि अतीन्द्रियत्वं दुर्निवार्यम्। अवश्यमेव स्वीकर्तव्यं घटादीनामपि अप्रत्यक्षत्वं। तथा च स्वीकारे अनुभवविरोधः विद्यते। यतोहि घटः अस्माकं सर्वेषां प्रत्यक्षसिद्धः, परमाणवस्तु न प्रत्यक्षसिद्धाः। तर्हि प्रत्यक्षासिद्धयोः को नाम बुद्धिमान् अभेदं स्वीकुर्यात्? द्वयोः भेदः स्वीकर्तव्यः। तर्हि परमाणूनाम् अतीन्द्रियत्वात् घटादीनां प्रत्यक्षत्वात् च यदि घटादीनां प्रत्यक्षता भवति, परमाणूनाम् अप्रत्यक्षता भवति, अतएव परमाणुसमूहात्मकत्वं घटादीनां नैव स्वीकर्तुं शक्यं। तदेवाह न च परमाणूनाम् अतीन्द्रियत्वात् घटादीनां प्रत्यक्षं न स्यादिति वाच्यं। तत्र समाधानमुच्यते, भोः एवं नास्ति यत् परमाणूनाम् अप्रत्यक्षत्वे परमाणुसमूहस्यापि अप्रत्यक्षता। यतोहि भवति अस्माकं तादृशः अनुभवः, दूरात् एकः केशः अप्रत्यक्षः भवति, परन्तु केशसमूहस्तु प्रत्यक्षः भवति। दूरात् यदा पश्यामः तदा केशस्तु अप्रत्यक्षः, परन्तु केशसमूहः प्रत्यक्षः भवति। तर्हि यथा एकस्य केशस्य दूरे अप्रत्यक्षत्वेपि तत्समूहस्य प्रत्यक्षता भवति, तथैव एकस्य परमाणोः अप्रत्यक्षत्वेपि परमाणुसमूहस्य प्रत्यक्षता भविष्यति। इति का क्षतिः? इति का समस्या? तथैव स्वीकर्तुं शक्यं। तर्हि समाधानम् इदानीं यदुक्तमस्ति तदेव पठामः। एकस्य परमाणोरप्रत्यक्षत्वेपि तत्समूहस्य प्रत्यक्षत्वसम्भवात्, यथा एकस्य केशस्य दूरे अप्रत्यक्षत्वेपि तत्समूहस्य प्रत्यक्षत्वं। यथा एकः केशः दूरे विद्यमानः सन् अप्रत्यक्षः भवति, परन्तु केशसमूहः दूरे विद्यमानः सन्नपि प्रत्यक्षः भवति, तथैव अत्रापि स्यात्। यदि एकस्य अप्रत्यक्षता, तर्हि आवश्यकं न भवति एतत् यत् समूहस्यापि अप्रत्यक्षता भवेत्। एकस्य अप्रत्यक्षतायामपि समूहस्य प्रत्यक्षता भवितुमर्हति। तर्हि अत्रापि परमाणोः अप्रत्यक्षत्वेपि परमाणुसमूहस्य प्रत्यक्षता भविष्यति। का क्षतिः? तदेव अत्र पूर्वपक्षरूपेण आशंका समुपस्थापिता। एकस्य परमाणोरप्रत्यक्षत्वेपि तत्समूहस्य प्रत्यक्षत्वसम्भवात्। एकस्य परमाणोः अप्रत्यक्षत्वेपि तत्समूहस्य प्रत्यक्षत्वं सम्भवति। यथा एकस्य केशस्य दूरे अप्रत्यक्षत्वेपि तत्समूहस्य प्रत्यक्षता भवति, तथैव अत्रापि स्वीकर्तुं शक्यं। तत्र पुनः प्रश्नः क्रियते न्यायदिशा, यत् अस्माकम् एतादृशः अनुभवः अस्ति, एको घटः स्थूलः, एको घटः स्थूलः इति अस्माकं जायमाना बुद्धिः।
अस्याः बुद्धेः कथम उपपत्तिः? यदि एकः अस्याः बुद्धेः प्रामाण्यं सर्वैः स्वीकर्तव्यं, यतो हि एतादृशः अस्माकं सर्वेषाम् अनुभवः अस्ति। एको महान् घटः, एकः स्थूलो घटः, तर्हि एकः स्थूलो घटः इति या बुद्धिर्भवति सा बुद्धिः कथं भवेत्? यदि भवदुक्तरीत्या समूहेनैव सर्वोऽपि व्यवहारः भवति इति स्वीकुर्मश्चेत्, तर्हि स प्रश्नः अत्र समुपस्थापितः। न चैको घटः स्थूल इति बुद्धेरनुपपत्तिरिति वाच्यम्। अर्थात एको घटः स्थूलः इति बुद्धिरनुपपन्ना भवेत्, यतो हि भवदुक्तरीत्या तत्र घट इति प्रतीतिः कुत्र जायते? न एकस्मिन् घटे, एकस्तु घटस्तत्र नास्ति। तर्हि एकत्व प्रतीतिः भ्रमात्मिका स्वीकर्तव्या, स्थूलत्व प्रतीतिर्भ्रमात्मिका स्वीकर्तव्या, घटत्व प्रतीतिरपि भ्रमात्मिका स्वीकर्तव्या। तत् एतत् सर्वमपि भ्रमात्मकं स्वीकर्तव्यं, तर्हि अस्माकं सर्वोऽपि व्यवहारः भ्रमात्मक एव भवेदिति स्वीकर्तव्यं भवति। कः बुद्धिमान् एवं स्वीकुर्यात् इति प्रश्ने उच्यते भोः तत्र काचित् समस्या नास्ति। यतो हि एको महान् धान्यराशिरिति वद् उपपत्तेः, तथा हि भवति एतादृशी प्रतीतिस्तु जायते। वयं सर्वेपि तादृशं व्यवहारं कुर्मः, तथा व्यवहरामः। यतो हि एकः महान् धान्यराशिः इति अस्माकं सर्वेषाम् अनुभवः, सर्वेषामेव व्यवहारः। वस्तुतः तत्र पश्यतु, धान्यराशौ धान्यसमूहे एकत्वं नास्ति। कुतः? समूहस्य समूहिभिः अभिन्नत्वात्। समूहः समूहिभिः भिन्नः न भवति। समूहिनाम् अनेकता, तर्हि समूहस्य कथम् एकता भवेत्? पुनश्च धान्यानां क्षुद्रत्वात् महत्ता कथं भवेत्? तर्हि धान्यानां क्षुद्रता अपि विद्यते, एकत्वमपि नास्ति, परन्तु अस्माकं सर्वेषामपि तथा व्यवहारः भवति। एको महान् धान्यराशिः, तथैव घटः पटः, एकः घटः स्थूलः इति या बुद्धिर्भवति, सा बुद्धिर्या भवति, सा बुद्धिरपि तथैव जायते इति स्वीकुर्मः। तत्र काचिदपि समस्या नास्ति एवं स्वीकारे। तदेवाह एको महान् धान्यराशिरिति वद् उपपत्तेः मैवम्। इदानीं तावत् न्यायदिशा अस्याः समस्यायाः अस्य पूर्वपक्षस्य खण्डनम् आरभते, सिद्धान्तपक्षम् आरभते ग्रन्थकारः। उच्यते भोः परमाणोरतीन्द्रियत्वेन तत्समूहस्यापि प्रत्यक्षत्वायोगात्। तत्र प्रश्नः अयमस्ति, परमाणवस्तु अतीन्द्रियाः सन्ति। अतीन्द्रियाः परमाणवः यदि सन्ति, तर्हि अतीन्द्रियाणां परमाणूनां यः समूहः स समूहोऽपि अतीन्द्रिय एव स्यात्। अर्थात् तत्समूहस्य प्रत्यक्षता न भवितुमर्हति। इदानीं प्रष्टुं शक्यते यद् भवद्भिः यथा समाधीयते तस्य उत्तरं तु अस्माभिः पूर्वमेव प्रदत्तमस्ति। यतो हि अस्माभिः एवं प्रोक्तमस्ति यत् केशसमूहस्तु प्रत्यक्षसिद्धः भवति, दूरस्थकेशः प्रत्यक्षसिद्धो न भवति, परन्तु केशसमूहस्तु प्रत्यक्षसिद्धः भवति। तर्हि अनया रीत्या यदि दूरस्थकेशः प्रत्यक्षः नास्ति, केशसमूहः प्रत्यक्षः अस्ति, तथैव परमाणुविषयेऽपि समाधानं कुतो न दातुं शक्यं? तत्रोत्तरमुच्यते यत् वस्तुतः तत्र अन्तरमस्ति। किमन्तरं? दूरस्थकेशः स्वभावाद् अतीन्द्रियो नास्ति, परमाणुस्तु स्वभावाद् अतीन्द्रियः इति महद्वैलक्षण्यं द्वयोः। तर्हि दूरस्थकेशस्य स्वभावतः अतीन्द्रियत्वाभावेपि कारणान्तराभावात् प्रत्यक्षता न भवति, परन्तु परमाणोस्तु स्वभावदेव तादृशः। परमाणोः यत् परिमाणमस्ति तत्परिमाणमेव तादृगस्ति, यत् परमाणुः प्रत्यक्षः नरः।
तर्हि परमाणुः अतीन्द्रियः सन् परमाणुसमूहोऽपि अतीन्द्रिय एव भवेत्। परमाणोः अप्रत्यक्षता चेत् परमाणुसमूहस्यापि अप्रत्यक्षता इति कथं कारं परमाणुसमूहस्य प्रत्यक्षता भवेदिति समस्या। तदेव परमाणोरतीन्द्रियत्वेन तत्समूहस्यापि प्रत्यक्षत्वायोगात्। दूरस्थकेशस्तु नातीन्द्रियः। यतो हि कुतः दूरस्थकेशस्तु नातीन्द्रियः? अर्थात् स्वभावात् दूरस्थकेशस्य परमाणुभ्यः कथं भेदः? तदाह सन्निधाने तस्यैव प्रत्यक्षत्वात्। यदा तस्य सन्निधानं भवति, अर्थात यदा केशस्य इंद्रिय सन्निधानमस्ति तदा एकोऽपि केशः चक्षुषा दृश्यः भवति। यदा केशः एकोऽपि चक्षुषः पार्श्वे स्थाप्यते तदा सः एकोऽपि केशः दृष्टिपथम् आयाति, प्रत्यक्षसिद्धः भवति। तेनेदमायाति यत् केशः अतीन्द्रियः नास्ति। केशस्य अतीन्द्रियत्वाभावात् परमाणोः तु अतीन्द्रियत्वात् इति द्वयोर् स्वाभाविकं वैलक्षण्यमस्ति। स्वाभाविकवैलक्षण्यवशात् परमाणुसमूहस्य प्रत्यक्षता न भवितुमर्हति। केशस्य प्रत्यक्षत्वात् केशसमूहस्यापि प्रत्यक्षता भवितुमर्हति। सन्निधाने तस्यैव प्रत्यक्षत्वात्। इदानीं तावत् स्वयं तत्र किमपि आक्षिपति ग्रन्थकारः, न च तदानीं दृश्यपरमाणुपुञ्जस्य उत्पन्नत्वात् न प्रत्यक्षत्वेपि विरोध इति वाच्यम् अदृश्यस्य दृश्यानुपादानत्वात्। यदि भवान् वदति यत् अस्तु नाम परमाणवः ये सन्ति ते प्रतिक्षणम् उत्पादविनाशशीलाः, यतो हि सर्वमपि क्षणिकमस्ति, सर्वमपि क्षणभङ्गुरमस्ति, तर्हि प्रथमः परमाणुसमूहः अप्रत्यक्षः। परन्तु तस्मात् अप्रत्यक्षात् परमाणुसमूहात् प्रत्यक्षपरमाणुसमूहस्य उत्पत्तिर्भवति इति स्वीक्रियते चेत् तर्हि का क्षतिः? तत् तया रीत्या तु प्रत्यक्षमपि उपपादयितुं शक्यं। तदेव स एव प्रश्नः इदानीं समुपस्थापितः। न च तदानीं दृश्यपरमाणुपुञ्जस्य उत्पन्नत्वात् न प्रत्यक्षत्वेपि विरोध इति वाच्यं तदुच्यते न च वाच्यं। कुतः? अदृश्यस्य दृश्यानुपादानत्वात्। यद् अदृश्यं तद् दृश्यस्य उपादानकारणं न भवति। अन्यथा तत्र इदम् अवगन्तव्यं, दृश्यस्य उपादानं यद् भवति तद् दृश्यमेव भवति, अपि तु दृश्यस्य कदाचिदपि तादृशम् अदृश्यम् उपादानं न भवति। यद्यपि न्यायनयेपि अत्र प्रश्नः समुपस्थितो भवति, यतो हि नैयायिकाः अपि परमाणोः द्वैणुकोपादानतां स्वीकुर्वन्ति, द्वैणुकस्य त्रसरेणुपादानतां स्वीकुर्वन्ति। तर्हि द्वैणुकस्य त्रसरेणुं प्रति उपादानतां नैयायिकाः स्वीकुर्वन्ति, द्वैणुकं प्रति च परमाणोः उपादानतां स्वीकुर्वन्ति। तर्हि परमाणुस्तु अतीन्द्रियः, द्वैणुकोऽपि अतीन्द्रियः। द्वैणुकः परमाणुश्च अतीन्द्रियौ अप्रत्यक्षौ भवतः, परन्तु त्रसरेणुः प्रत्यक्षसिद्धः भवति, दृश्यः भवति। तर्हि न्यायनयेऽपि स प्रश्नः समुपस्थितो भवति यत् दृश्यस्य दृश्यं प्रति अदृश्यस्य कथम् उपादानता? दृश्यं त्रसरेणुं प्रति अदृश्यस्य द्वैणुकस्य अदृश्यस्य परमाणोः उपादानता कथं भवेत्? द्वैणुकस्य त्रसरेणुं प्रति उपादानतां तु नैयायिकोऽपि स्वीकरोति। तर्हि एषः प्रश्नः अग्रे समुपस्थाप्यते। इदानीमेव प्रायशः अग्रे कतिचित् पङ्क्त्यनन्तरं स्वयमेव समाधीयते। इदानीं तत्समाधानं न वच्मि, ग्रन्थरीत्या एव कथयामि। परन्तु एषः प्रश्नस्तु न्यायनयेऽपि समुपस्थितः भवति। तस्य समाधानं किं भवति इति अग्रे कथयामि। परन्तु अत्र बौद्धमतोपरि एषः प्रश्नः समुपस्थापितः अदृश्यस्य दृश्यानुपादानत्वात्। तत्र का समस्या?
अदृश्यस्य दृश्योपादानत्वे का समस्या अस्ति? उच्यते भोः, यदि अदृश्यं दृश्योपादानं भवेत् तर्हि अदृश्यस्य दृश्योपादानतायां कश्चन नियमः स्वीकर्तव्यः, कश्चन आधारः स्यादिति स्वीकर्तव्यम्। अन्यथा अदृश्यस्य विनैव किमपि कारणं स्वभावादेव कदाचित् दृश्योपादानता भवति इति स्वीकारे, यतोहि भवद्भिस्तथैव क्रियते। परमाणुसमूहः अदृश्यः, झटित्येव स परमाणुसमूहः अदृश्यः दृश्यं परमाणुसमूहम् उत्पादयति। तर्हि तत्र किमपि निर्धारकं कारणं नैव व्यवस्थितं भवति। विनैव कञ्चित् निर्धारकं व्यवस्थितं कारणं यदि भवान् तत्र एतत् स्वीकरोति यत् तत्र अदृश्यात् दृश्यस्य उत्पत्तिर्भवति, तर्हि महती समस्या। का समस्या? चक्षुरुष्मादिसन्ततेः कदाचित् दृश्यत्व प्रसंगात्। चक्षुषः तैजसत्वं भवति। पुनश्च चक्षुः यद् भवति, चक्षुरपि वस्तुतः किं भवति? चक्षुरपि वस्तुतः तेजः परमाणु संघातरूपमेव स्वीकर्तव्यं भवद्भिः। यथा घटः परमाणु समूहरूपः, तथैव चक्षुरिन्द्रियमपि तेजः परमाणु समूहम् एव स्वीकर्तव्यं, समूहरूपमेव स्वीकर्तव्यं। यतोहि चक्षुषः तैजसत्वमस्ति, पुनश्च चक्षुः कार्यमस्ति, परमाणुरूपं न भवितुमर्हति, परमाणुसमूहरूपं भवितुमर्हति, किं वा परमाणुसमूहात् जायमानं भवितुमर्हति। भवांस्तु वदति समूहात् कश्चन अवयवी नास्ति, समूह एव विद्यते, समूहादेव सकलकार्योत्पादः सकलकार्यव्याख्यानं भवितुमर्हति इति भवान् वदति। तर्हि यदि अनया रीत्या स्वीक्रियते चेत् तर्हि कश्चन निर्धारकः तत्र नास्ति। निर्धारकाभावे चक्षुरुष्मादिसन्ततिः कदाचित् दृश्या भवेत्। चक्षुषः ऊष्मासन्ततिः या भवति, सा ऊष्मासन्ततिः कदाचित् प्रत्यक्षा भवेत्, कदाचित् दृश्या भवेत्। अन्यथा चक्षुरुष्मादिसन्ततेः कदाचित् दृश्यत्व प्रसंगात्। अर्थात् यदि घटादौ कदाचित् एवं भवति यत् स्वयमेव अदृश्यात् समूहात् दृश्यसमूहस्य उत्पत्तिर्भवति, तर्हि अत्रापि कदाचित् अदृश्यात् इन्द्रियात्, यतोहि इन्द्रियं किमस्ति? वस्तुतः समूहात्मकमेव, परमाणुसमूहरूपमेव, अदृश्यं तदस्ति। कदाचित् तत्रापि दृश्यमिन्द्रियम् उत्पन्नं भवेत्, तत्तु न स्वीकर्तुं शक्यम्। अन्यथा चक्षुरुष्मादिसन्ततेः कदाचित् दृश्यत्व प्रसंगात्। तत्र किमपि उदाहरणान्तरम् आनयति पूर्वपक्षी, वदति भोः एवं तु स्वीकर्तव्यमेव भविष्यति भवता यत् कदाचित् अदृश्यत् अपि दृश्यस्य उत्पत्तिर्भवति, अदृश्यदहनसन्ततेः दृश्यदहनोत्पत्तिर्भवति। तथा हि यदा कटाहे तैलं निक्षिप्यते, कटाहस्य अधोभागे अग्निः ज्वलति, तर्हि कतिपयक्षणानन्तरम् अतितप्ततैलादौ, अतितप्तं तैलं यदा भवति तर्हि तस्मिन् अतितप्ततैलादौ प्रथमम् अदृश्यदहनं भवति, कालान्तरे तु दृश्यदहनोत्पत्तिरपि भवति। कदाचित् कटाहोपर्यपि अग्निः दृश्यते, तर्हि तत्र तु अवगन्तव्यं भवति अतितप्ततैलादौ अदृश्यदहनसन्ततेः दृश्यदहनोत्पत्तिर्भवति इति वाच्यं तत्रोच्यते, न च वाच्यं। कुतः उच्यते? तत्र तदन्तः पातिभिर्दृश्यदहनावयवैः स्थूलदहनोत्पत्तेरुपगमात्। उच्यते भो तत्रापि एवं नास्ति यत् दृश्यदहनसन्ततिः अदृश्यदहनसन्ततेरुत्पन्ना भवति इति न, अपि तु तत्रापि तैलान्तरः पाति यः दृश्यः दहनावयवः, ये तावत् दृश्याः दहनावयवाः भवन्ति, तैलान्तः पातिनः ये दृश्याः वह्न्यवयवाः भवन्ति, तैरेव अवयवैः स्थूलवह्नेरुत्पत्तिर्भवति, स्थूलदहनोत्पत्तेरुपगमात्।
तर्हि अनया रीत्या तत्रापि एतद् न स्वीक्रियते यत् अदृश्यात् दृश्यस्य उत्पत्तिः, तत्रापि दृश्यादेव दृश्यस्य उत्पत्तिर्भवति इति स्वीकर्तव्यम्। न च वाच्यम् तत्र तदन्तः पातिभिर्दृश्यदहनावयवैः स्थूलदहनोत्पत्तेरुपगमात् न च अदृश्येन द्वेणुकेन कथं दृश्यत्रश्रेणोरुत्पत्तिरिति वाच्यम्। इदानीं तावत् न्यायमतम् आक्षिपति पूर्वपक्षी। यतो हि मया पूर्वमेव प्रोक्तमासीत् यत् नैयायिकानाम् उपरि अपि स प्रश्नः आगच्छति यत् भवानपि तथा स्वीकरोति अदृश्यात् दृश्योत्पत्तिं, तर्हि अदृश्यात् दृश्योत्पत्तिः कथं भवेत्? न च अदृश्येन द्वेणुकेन कथं दृश्यत्रसरेणोरुत्पत्तिरिति वाच्यम्। अदृश्यः द्वेणुकं तावद् अदृश्यमस्ति, अदृश्यात् द्वेणुकात् दृश्यस्य त्रसरेणोरुत्पत्तिः भवद्भिरपि स्वीकर्तव्या, सा कथं भवेत्? सा तु न भवितुमर्हति इति प्रश्नः भवति। तं प्रश्नम् उपस्थाप्य तस्य समाधानं वदति ग्रन्थकारः। न च अदृश्येन द्वेणुकेन कथं दृश्यत्रसरेणोरुत्पत्तिरिति वाच्यम् यतो न दृश्यत्वम् अदृश्यत्वं वा कस्यचित् स्वभावादाचक्ष्महे किन्तु महत्व उद्भूत रूपादि कारण समुदायवतो दृश्यत्वं तदभावे च अदृश्यत्वम्। नैयायिकः समादधाति यत् वस्तुतः वयम् एवं न कथयामः यत् दृश्यत्वं वा अदृश्यत्वं वा स्वाभाविकं भवति इति न वयं वदामः, अपितु अस्माकम् अयं पक्षः अस्ति यत् यत्र महत्व उद्भूत रूपादि कारण सामग्री विद्यते तस्य दृश्यत्वं भवति, यत्र तु महत्व उद्भूत रूपादि कारण सामग्री नास्ति तस्य अदृश्यत्वं भवति। तदेवाह यतो न दृश्यत्वम् अदृश्यत्वं वा कस्यचित् स्वभावादाचक्ष्महे किन्तु महत्व उद्भूत रूपादि कारण समुदायवतो दृश्यत्वं तदभावे च अदृश्यत्वम्। तर्हि यत्र महत्वमस्ति उद्भूतरूपमस्ति तत्र महत्व उद्भूतरूपादि कारण सामग्री सत्त्वे द्रव्यस्य प्रत्यक्षं जायते, यत्र तु महत्व उद्भूतरूपादि कारण सामग्री नास्ति तस्य द्रव्यस्य प्रत्यक्षं न भवति। इत्येव दृश्यादृश्य विवेकः। अनयैव रीत्या किं दृश्यमस्ति किम् अदृश्यमस्ति इति विवेक्तुं शक्यम्। अतएव यदि तत्र कुत्रचित् उद्भूतरूपमस्ति महत्वम् अपि विद्यते तर्हि तस्य प्रत्यक्षता भवति, यत्र तु महत्वम् उद्भूतरूपवत्वम् एतद्वयं नास्ति तस्य प्रत्यक्षता न भवति, तर्हि तत्र स्वाभाविकं कस्यचित् दृश्यत्वं स्वाभाविकं कस्यचित् अदृश्यत्वम् इति नास्ति। तदेवाह अतो यतो न दृश्यत्वम् अदृश्यत्वं वा कस्यचित् स्वभावादाचक्ष्महे किन्तु महत्व उद्भूतरूपादि कारण समुदायवतो दृश्यत्वं तदभावे च अदृश्यत्वम्। तथा च त्रसरेणोर्महत्वात् प्रत्यक्षत्वं न तु द्वेणुकादेस्तदभावात्। तर्हि किं भवति? द्वेणुकात् जायमानः त्रसरेणुः प्रत्यक्षः। कथं तावत्? यतोहि त्रसरेणोः द्वेणुकस्य वा स्वभावः अप्रत्यक्षता नास्ति, अदृश्यता द्वयोरनयोः स्वभावः नास्ति। यत्र कारण सामग्री सन्निधानं तस्य प्रत्यक्षता, अर्थात यत्र महत्वं भवति उद्भूत रूपं च विद्यते तस्य प्रत्यक्षं भवति। तर्हि महत्वम् उद्भूत रूपं च द्वेणुके नास्ति, अतएव द्वेणुकस्य प्रत्यक्षता न भवति। त्रसरेणौ तु महत्वमपि विद्यते उद्भूत रूपवत्वमपि विद्यते। यतो हि महत्वमुत्पन्नम् उद्भूतरूपत्वं रूपमपि उत्पन्नम्, अतएव तस्मिन् त्रसरेणौ महत्वस्य उद्भूतरूपस्य च द्वयोरपि सत्त्वात् त्रसरेणोः प्रत्यक्षता भवति। तदेव तथा च त्रसरेणोर्महत्वात् प्रत्यक्षत्वं न तु द्वेणुकादेस्तदभावात्। न हि त्वन्मतेऽपि सम्भवति इदं। भवान् तु नैवं स्वीकृत्य समाधातुमर्हति। भवान् यदि तथा समाधातुम् इच्छति चेत् तर्हि तत् सम्यक् नास्ति। तत्र कारणमिदं, यतो हि भवद्भिस्तु एवं प्रोच्यते यत् अदृश्यात्
परमाणुपुञ्जात् दृश्यस्य परमाणुपुञ्जस्य उत्पत्तिः, परन्तु अदृश्यात् परमाणुपुञ्जात् दृश्यस्य परमाणुपुञ्जस्य उत्पत्तिः कथं भवेत्? तत्र कश्चन धर्मः तादृशः नास्ति। स्वभावतः एव स्वाभाविकी अदृश्यता, स्वाभाविकी च दृश्यता भवद्भिः स्वीकर्तव्या। सति चैवं महान् विरोधः, महदसमञ्जसम् एतद्भवति। यतोहि अदृश्यः परमाणुपुञ्जः दृश्यं परमाणुपुञ्जं न उत्पादयितुं शक्नोति। तदेव तथा च त्रसरेणोर्महत्वात् प्रत्यक्षत्वं न तु द्वेणुकादयस्तदभावात् न हि त्वन्मतेऽपि संभवति इदं परमाणु महत्वाभावात्। यतो हि भवतां सिद्धान्तानुसारं परमाणु तु महत्वं नास्ति। यदि परमाणु महत्वं नास्ति तर्हि एकस्मिन् परमाणु समूहे महत्वं नास्ति, अपरस्मिन् परमाणु समूहे भी महत्वं नास्ति। तर्हि द्वयोः परमाणु समूहयोः साम्यात् यदि प्रथमः परमाणु समूहः अप्रत्यक्षः तर्हि द्वितीयोऽपि परमाणु समूहः अप्रत्यक्ष एव स्यात्, प्रत्यक्षः कदाचिदपि न भवेत्। तदेव न हि त्वन्मतेऽपि संभवति इदं परमाणु महत्वाभावात्। इत्थञ्च अवयविसिद्धौ तेषामुत्पादविनाशयोः प्रत्यक्षसिद्धत्वाद् अनित्यत्वम्। अनया रीत्या सिद्धः अवयवी। सिद्धः अवयवी नाम अनया रीत्या इदम् आगतं यत् परमाणुपुञ्जात् व्यवहारः न भवितुमर्हति। परमाणुपुञ्जात् व्यवहारस्य असम्भवात् परं कश्चन अवयवी स्वीकर्तव्यः। यतो हि अवयवी यदि स्वीकृतश्चेत् तर्हि तस्मिन् अवयविनि धर्माः भवितुमर्हन्ति। यदि अवयवी न स्वीकृतश्चेत् तर्हि तत्र धर्माः अपि न भवितुमर्हन्ति। अत एव केवलं परमाणुपुञ्जाद् व्यवहारः न भवितुमर्हति। परमाणुपुञ्जेभ्यः भिन्नः कश्चन अतिरिक्तः अवयवी स्वीकर्तव्यः। स अवयवी स्वीकृतश्चेत् तस्य अवयविनः नित्यता तु न भवितुमर्हति। तस्य उत्पादविनाशशीलता स्वीकर्तव्या, उत्पत्तिः स्वीकर्तव्या, विनाशश्च स्वीकर्तव्यः। सति चैवम् उत्पादोऽपि प्रत्यक्षतः सिद्धः। कथं? यदि घटः प्रत्यक्षः, घटः प्रत्यक्षसिद्धः, यदि अयं घटः इति प्रतीतिः घटमवगाहते तर्हि घटः ध्वस्तः इति प्रतीतिः, घटः उत्पन्नः इति प्रतीतिः, घटस्य विनाशं घटस्य उत्पत्तिं च अवगाहते इति स्वीकर्तव्यं। तर्हि उत्पादोऽपि सिद्धः, विनाशोऽपि सिद्धः, अवयवी अपि सिद्धः। अनया रीत्या अवयविनः सिद्धौ सन्त्याम् उत्पादस्यापि सिद्धत्वात् विनाशस्यापि सिद्धत्वात् प्रत्यक्षतः सिद्धत्वात् अनित्यत्वं भवति अवयविनः। तदेव इत्थञ्च अवयविसिद्धौ तेषामुत्पादविनाशयोः प्रत्यक्षसिद्धत्वात् अनित्यत्वं। कस्य अनित्यत्वं? अवयविनः अनित्यत्वं। तेषां च अवयवधारायाः अनन्तत्वे तर्हि इदं तावदावश्यकं यत् परमाणुपुञ्जैः निर्वाहः न भवितुमर्हति। परमाणुपुञ्जेभ्यः भिन्नः कश्चन अवयवी अस्ति। इदानीं तावद् यदि अवयवी अस्ति, अवयवी अन्यः, परमाणुपुञ्जः अन्यः इति आगतम्। इदानीं तावत् प्रश्नः भवति यत् किं सर्वोऽपि अवयवी समान एव भवति, किं वा तत्रापि कश्चन भेदः भवति? तर्हि उच्यते तत्र अवयवधारा, अवयवधारायाः अनन्तता न भवितुमर्हति। अवयवधारायाः कुत्रचित् विश्रान्तिः स्वीकर्तव्या। यथा घटः अस्ति, घटस्य अवयवधारा कुत्रचित् विश्रान्तिम् अधिगच्छति। घटस्य कारणं भवति कपालद्वयं, कपालस्य कारणं भवति कपालिका, कपालिकायाः कारणं किमपि अन्यत्, तस्य कारणं किमपि अन्यत् इति रीत्या घटादारभ्य परमाणुपर्यन्तम् एषा अवयवधारा प्रचलति। तथैव सर्वत्रापि स्वीकर्तव्यम् इति नैयायिकानां सिद्धान्तः। मास्तु तत्र अवयवधारायाः कुत्रचित् विश्रान्तिः, कुत्रचित् अवयवधारायाः विश्रान्तिर्भवति इति स्वीकारस्य किं प्रयोजनं? कुतः एतत् स्वीकर्तव्यं?
तदुच्यते। यदि अवयवधारा कुत्रचित् विश्रान्ता न भवेत् चेत् तस्याः अवयवधारायाः अनन्तत्वे मेरुशर्षपयोरपि साम्यप्रसङ्गः। मेरुपर्वतस्य सर्षपस्य च समता आपन्ना भवेत्। कथम्? यतोहि अवयवधारायाः कुत्रचित् विश्रान्तिः नास्ति, एषापि अवयवधारा चलति, अपरापि मेरोः अवयवधारा अनवरतं चलति, अनन्ता सा। तथैव सर्षपस्यापि अवयवधारा अनन्ता अस्ति। यदि द्वयोरपि अनन्तता तर्हि द्वयोः साम्यप्रसङ्गः। अतः कुत्रचित् विश्रामः वक्तव्यः। कुत्रचित् सा अवयवधारा विश्रान्तिमेति विश्रान्तिमधिगच्छति इति स्वीकर्तव्यम्। यत्र तावद् अवयवधारायाः विश्रान्तिः तस्य अनित्यत्वं वा स्यात् नित्यत्वं वा भवेत् इति प्रश्नः। यत्र तु विश्रामस्तस्य अनित्यत्वे असमवेतकार्योत्पत्तिप्रसङ्गात् तस्य नित्यत्वम्। यदि तस्य अनित्यता भवेत्, यत्र विश्रामः भवति, यदि सः अपि अनित्यः भवेत्, तर्हि एतत् स्वीकर्तव्यं यत् असमवेतकार्यम् उत्पन्नं भवति। असमवेतकार्यम् उत्पन्नं भवति नाम तत्र कार्यकारणभावनियम एव न भवेत्। कस्माच्चिदपि कारणात् किञ्चिदपि कार्यम् उत्पन्नं भवेत्। असमवेतकार्योत्पत्तेः अयमेव अभिप्रायः। असमवेतभावकार्योत्पत्तिप्रसङ्गः। असंवेतकार्योत्पत्तिप्रसङ्गः नाम असंवेतभावकार्योत्पत्तिप्रसङ्गः। यतोहि अभावात्मकं कार्यं तु असंवेतमपि उत्पन्नं भवति, तत्र समस्या नास्ति। ध्वंसस्तु असंवेत एव भवति। तर्हि असंवेतकार्योत्पत्तिप्रसङ्गः स्यात्। अत एव यत्र विश्रामः भवति तस्य नित्यत्वं स्वीकर्तव्यं, परमाणोः नित्यता स्वीकर्तव्या। तथा च महत्परिमाणतारतम्यस्य गगनादौ विश्रान्तत्वमिव अणुपरिमाणतारतम्यस्यापि क्वचित् विश्रान्तत्वम् अस्ति इति तस्य परमाणुत्वसिद्धिः। तर्हि किं भवति? महत्परिमाणतारतम्यं कुत्रचित् विश्रान्तिमधिगच्छति, विश्रान्तिमेति कुत्र विश्रान्तिमधिगच्छति? गगनादौ विश्रान्तिमधिगच्छति। तर्हि तथैव अणुपरिमाणतारतम्यमपि क्वचित् विश्रान्तं भवेत्। कुत्र विश्रान्तं तद्भवति? परमाणौ विश्रान्तं भवति। तो यत्र विश्रान्तं तस्य परमाणुत्वं सिद्धम्। इदानीं तावत् प्रश्नः अयम् उपस्थापयितुं शक्यते यत् कुतस्तावत् परमाणुपर्यन्तगमनं? कुतो न केवलं परमाणुपर्यन्तगमनं? कुतः? कुतो न त्रसरेणुष्वेव विश्रान्तिः भवेत्? कुतो न? यतोहि त्रसरेणूनां प्रत्यक्षता अस्ति। तर्हि त्रसरेणौ एव न च त्रसरेणावेव विश्रामोऽस्ति इति वाच्यं तत्र उच्यते। तत्रापि अनुमा कर्तव्या। अनुमानं तत्र विद्यते। यदनुमानं त्रसरेणौ विश्रान्तिं वारयति तदनुमानमिदमस्ति। त्रसरेणुः सावयवः चाक्षुषद्रव्यत्वात्। चाक्षुषद्रव्यत्वात् त्रसरेणोः सावयवत्वं स्वीकर्तव्यं घटवद् इत्यनुमानेन त्रसरेणोरपि सावयवत्वसिद्धिः भवति। पुनश्च त्रसरेणोः अवयवाः सावयवाः महदारम्भकत्वात् कपालवत्। त्रसरेणोः ये अवयवाः भवन्ति अर्थात् द्वेणुकः यः भवति सोऽपि सावयवः भवति। कुतः? महत् परिमाणयुक्तस्य आरम्भकत्वात्, यथा कपालवत्। अनया रीत्या अनुमानेन त्रसरेणोः अवयवाः अपि सावयवाः सिद्धाः भवन्ति। अत एव त्रसरेणौ विश्रान्तिः न भवितुमर्हति, द्वेणुकेऽपि विश्रान्तिर्न भवितुमर्हति। द्वेणुकानामपि अवयवाः स्वीकर्तव्याः भवन्ति, तर्हि परमाणुसिद्धिः भवति। इदानीं तावत् प्रश्नः कर्तुं शक्यते यत् परमाणूनामपि कथं न सावयवत्वं स्यात्? तत्र उच्यते अनवस्थाभिया तत्र विश्रान्तिः कर्तव्या। पुनश्च अस्यानुमानस्य त्रसरेणोः ये अवयवाः तेषां सावयवत्वसाधकस्य अनुमानस्य अप्रयोजकत्वम् अनुकूलतर्करहितत्वम् आशङ्कते। न च इदम् अप्रयोजकं, तत्र उच्यते इदम् अप्रयोजकं नास्ति, अर्थात् इदम् अनुकूलतर्करहितं न भवति। किं कारणम्? अपकृष्टमहत्त्वं प्रति अनेकद्रव्यवत्वस्य प्रयोजकत्वात्।
अपकृष्टमहत्परिमाणं प्रति अनेकद्रव्यवत्वं प्रयोजकं भवति। अतएव अनेकद्रव्यवत्वस्य प्रयोजकत्वात् अपकृष्टमहत्वं तत्र विद्यते। अतएव द्वैणुकस्य अपकृष्टमहत्परिमाणवत्वात् तस्यापि अनेकद्रव्यवत्वम् आवश्यकं भवति इति तस्य अवयवाः सिद्धाः भवन्ति। पुनश्च तत्र आशंका न चैवं क्रमेण तदवयवधारापि सिद्धेदिति वाच्यं। तत्र समाधानमुक्तम् अनवस्था भवेन तदसिद्धेः। अर्थात तत्र अनया रीत्या यदि विचारः क्रियते चेत् तर्हि अनवस्था स्यात्, अप्रामाणिककल्पनायाः कुत्रचिदपि विश्रान्तिर्न भवेत्। अतएव परमाणु विश्रामः कर्तव्यः। अत्रैव त्यज्यते। अग्रे पाठः अग्रिमदिने प्रचलिष्यति। धन्यवादाः।